श्रीमद्वाल्मीकि रामायणं युद्धकाण्डम् 51 सर्गः। तेषां तु तुमुलं शब्दं वानराणां महोजसां नर्दतां राक्षसैः सार्धं तदा शुश्राव रावणः स्निग्धगम्भीरनिर्घोषं श्रुत्वा तं निनदं वृषं सचिवानां ततस्तेषां मध्ये वचनमब्रवीत् यथा असौ सम्प्रहृष्टानां वानराणाम् उपस्थितः बहूनां सुमहान्नादः मेघानां इव गर्जतां सुव्यक्तं महती प्रीतिः एतेषां न अत्र संशयः तथा हि विपुलैः नादैः चुक्षुभे लवण अर्णवः तौ तु बुद्धौ शरैः तीक्ष्णैः भ्रातरौ रामलक्ष्मणौ अयं च सुमहान्नादः शङ्कां जनयतीव मे एवं च वचनं च उक्त्वा मन्त्रिणः राक्षसेश्वरः उवाच नैऋतान् तत्र समीपपरिवर्तिनः न्यायतां तूर्णमेतेषां सर्वेषां च वनौकसां शोककाले समुत्पन्ने हर्षकारणम् उत्थितं तथा उक्ताः ते सुसम्भ्राताः प्राकारम् अधिरुह्य च ददृशुः पालितां सेनां सुग्रीवेण महात्मना तौ तु मुक्तौ सुघोरेण शरबन्धेन राघवौ समुत्थितौ महाभागौ विषेदुः सर्वराक्षसाः सन्त्रस्तहृदयाः सर्वे प्राकारात् अवरुह्यते विवर्णा राक्षसा घोरा राक्षसेन्द्रमुपस्थिताः तद् अप्रियं दीनमुखाः रावणस्य च राक्षसाः कृष्णं निवेदयामासो यथावद् वाक्यकोविदाः यौ तौ इन्द्रजिता युद्धे भ्रातरौ रामलक्ष्मणौ निबद्धौ शरबन्धेन प्रकम्पभुजौ कृतौ विमुक्तौ शरबन्धेन दृश्येते तौ रणाजिरे पाशानिव गजौ चित्वा गजेन्द्र समविक्रमौ तच्छ्रुत्वा वचनं तेषां राक्षसेन्द्रः महाबलः चिन्ताशोकसमाक्रान्तः विवर्णवदनः अभवत् घोरैः दत्तवरैः बद्धौ शरैः आशीविशोपमैः अमोघैः सूर्यसङ्काशैः प्रमथ्य इन्द्रजिता युधि तद् अस्त्रबन्धम् आसाद्य यदि मुक्तौ रिपु मम संशयस्तम् इदं सर्वम् अनुपश्यामि अहं बलं निष्फलाः खलु संवृत्ताः शराः पावकतेजसः आदत्तं यैः तु सङ्ग्रामे रिपूणां जीवितं मम एवमुक्त्वा स्तु संकृतः निःश्वसन् उरगः यथा अब्रवीत् रक्षसां मध्ये धूम्राक्षं नाम राक्षसं बलेन महता युक्तः रक्षसां भीमविक्रमः त्वं वधाय आशु निर्याहि रामस्य सहवानरैः एवमुक्तस्तु धूम्राक्षः राक्षसेन्द्रेण धीमता परिक्रम्य ततः शीघ्रं निर्जगाम नृप आलयात् अभिनिष्क्रम्य तद्वारं बल अध्यक्षम् उवाचः त्वरयस्व बलं शीघ्रं किं चिरेण ईत्सतः धूम्राक्षवचनं श्रुत्वा बल अध्यक्षः बल अनुगः बलम् उद्योजयामास रावणस्य आज्ञया वृषं ते बद्धकण्ठा बलिनः घोररूपाः निशाचराः विनद्यमानाः संहृष्टाः धूम्राक्षं पर्यवारयन् विविध आयुध हस्ताश्च शूलमुद्गरपाणयः गदाभिः पट्टिशैर्दण्डैः आयसैः मुसलैरपि परिगैः बिन्दिपालैश्च बल्लैः पाशैः परश्वदैः निर्ययु राक्षसाः घोराः नर्दन्तः जलदा यथा रथैः कवचिनः तु अन्ये ध्वजैश्च सबलङ्कृतैः स्वर्णजालविहतैः करैश्च विविध आननैः कयैः परमशीघ्रैश्च गजैश्च एव मदोत्कटैः निर्ययुः नैऋत व्याघ्रा इव दुरासदाः वक्रसिंहमुखैः युक्तं करैः कनकभूषितैः आरुरोह रथं दिव्यं धूम्राक्षः करनिस्वनः स निर्यातः महावीर्यः धूम्राक्षः राक्षसैर्वृतः हसन् वै पश्चिमद्वारं हनुमान् यत्र तिष्ठति रथप्रवरमास्ताय करयुक्तं करस्वनं प्रयान्तं तु महाघोरं राक्षसां भीमदर्शनम् अन्तरिक्षगताः क्रूराः शकुनाः प्रत्यषेधयन् रथशीर्षे महाभीमः गृध्रश्च निपपातः ध्वज अग्रे ग्रथिताश्चैव निपेतुः कुणप अशनाः रुधिर आर्द्र महान् श्वेतः कबन्धः पतितः भुवि विस्वरं च उत्सृजन् नादान् धूम्राक्षस्य निपातितः ववर्ष रुधिरं देवः सञ्चचाल च मेदिनी प्रतिलोमं वायुः निर्गात समनिस्वनं तिमिर ओग आवृताः तत्र दिशश्च न चकाशिरे स तु उत्पातान् ततो दृष्ट्वा राक्षसानां भयावहान् प्रादुर्भूतान् सुघोरांश धूम्राक्षः व्यथितः अभवत् मुमुहुः राक्षसाः सर्वे धूम्राक्षस्य
पुरःसराः ततः सुभीमः बहुभिर्निशाचरैः वृतः अभिनिष्क्रम्य रणोत्सुकः बली ददर्श तां राघवबाहुपालितां महा ओगकल्पां भगवानरीं चमूम्। इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 51 सर्गः। सीतारामाभ्यां नमः। 52 सर्गः। धूम्राक्षं प्रेक्ष्य निर्यान्तं राक्षसं भीमविक्रमं विनेदुः वानराः सर्वे प्रकृष्टा युद्धकाङ्क्षिणः। तेषां सूतुमुलं युद्धं सञ्जज्ञे कपिराक्षसाम् अन्योन्यं पादपैः घोरैः निर्निघ्नतां शूलमुद्गरैः राक्षसैर्वानराः घोराः विनिकृताः समन्ततः वानरैः राक्षसाश्च अपि द्रुमैः भूमिसमीकृताः। राक्षसास्तु अभिसंक्रुद्धाः वानरान् निशितैः शरैः विव्यधुः घोरसङ्काशैः कङ्कपत्रैः अजिग्मगैः ते गदाभिश्च भीमाभिः पट्टिशैः कूटमुद्गरैः घोरैश्च परिगैश्चित्रैः त्रिशूलैश्चापि संश्रितैः विधार्यमाणाः रक्षोभिः वानराः ते महाबलाः अमर्षजनित उद्दर्शाः चक्रुः कर्माणि अभीतवत् शरनिर्भिन्नगात्राः ते शूलनिर्भिन्नदेहिनः जगृहुः ते द्रुमान् तत्र शिलाश्च हरियुतपाः ते भीमवेगाः हरयः नर्दमानाः ततस्ततः ममन्तो राक्षसान् वीरान् नामानि च बभाषिरे तद्बभूव अद्भुतं घोरं युद्धं वानरराक्षसां शिलाभिः विविधाभिश्च बहुशाकैश्च पादपैः राक्षसामतिताः केचिद् वानरैः जितकाशिभिः प्रवेमो रुधिरं केचित् मुखैः रुधिरभोजनाः पार्श्वेषु धारिताः केचित् राशीकृता द्रुमैः शिलाभिः चूर्णिताः केचित् दन्तैः विदारिताः ध्वजैः विमथितैः भग्नैः खड्गैश्च विनिपातितैः रथैः विध्वंसितैः केचित् व्यथिता रजनीचराः गजेन्द्रैः पर्वत आकारैः पर्वत अग्रैः वनौकसां मथितैः वाजिभिः कीर्णं स आरोहैः वसुधाथलं वानरैः भीमविक्रान्तैः उत्प्लुत्य वेगितैः राक्षसाः करजैः तीक्ष्णैः मुखेषु विनिधारिताः विषण्णवदनाः भूयः विप्रकीर्णशिरोर्हाः मूढाः शोणितगन्धेन निपेतुः धरणीतले अन्ये तु परमक्रुद्धाः राक्षसा भीमविक्रमाः तलैः एव अभिधावन्ति वज्रस्पर्शसमैः हरीन् वानरैः पातयन्तः ते वेगिता वेगवत्तरैः मुष्टिभिः चरणैर्दन्तैः पादपैश्च अवपोतिताः सैन्यं तु विद्रुतं दृष्ट्वा धूम्राक्षः राक्षसऋषभः रोषेण कदनं चक्रे वानराणां युत्सतां प्रासैः प्रमथिताः केचित् वानराः शोणितस्रवाः मुद्गरैः आहताः केचित् पतिता धरणीतले परिगैः मथिताः केचित् बिन्दिपालैश्च धारिताः पट्टिशैः मथिताः केचित् विह्वलन्तः गत असवः केचित् विनिहता भूमौ रुधिर आर्द्रवनौकसः केचित् विद्राविता नष्टाः संक्रुद्धैः राक्षसैः युधि विभिन्नहृदयाः केचित् एकपार्श्वेन शायिताः विदारिताः त्रिशूलैश्च केचित् आन्त्रैः विनिसृताः तत्सुभीमं महत् युद्धं हरिराक्षससङ्कुलं प्रबभौ शस्त्रबहुलं शिलापादपसङ्कुलं धनुर्जातन्त्रिमधुरं हिक्खाताळसमन्वितं मन्दस्थनितगीतं तद् युद्धगान्धर्वम् अबभौ धूम्राक्षस्तु धनुष्पाणिः वानरान् रणमूर्धनि हसन् विद्रावयामास दिशः तान् शरवृष्टिभिः धूम्राक्षेण अर्दितं सैन्यं व्यथितं प्रेक्ष्य मारुतिः अभ्यवर्तत संक्रुद्धः प्रगृह्य विपुलां शिलां क्रोधात् द्विगुणतां राक्षः पितुः तुल्यपराक्रमः शिलां तां पातयामास धूम्राक्षस्य रथं प्रति आपतन्तीं शिलां दृष्ट्वा गदामुद्यम्य सम्भ्रमात् रथात् आप्लुत्य वेगेन वसुधायां व्यतिष्ठत
सा प्रमत्य रथं तस्य निपपात शिलाभुवि स चक्रकोबरं स अश्वं स ध्वजं स शरासनं स भुङ्क्त्वा तु रथं तस्य हनुमान् मारुतात्मजः रक्षसां कदनं चक्रे स स्कन्दविटपैः द्रुमैः विभिन्नशिरसः भूत्वा राक्षसाः क्रुधिर उच्चिताः द्रुमैः प्रमथिताश्च अन्ये निपेतुः धरणीतले विद्राव्य राक्षसं सैन्यं हनुमान् मारुतात्मजः गिरेः शिखरमादाय धूम्राक्षम् अभिदुद्रुवे तम् आपतन्तं धूम्राक्षः गदाम् उद्यम्य वीर्यवान् विनर्दमानः सहसा हनुमन्तम् अभिद्रवत् तस्य क्रुद्धस्य रोषेण गदां तां बहुकण्टकां पातयामास धूम्राक्षः मस्तके अथ हनुमतः ताडितः स तया तत्र गदया भीमवेगया स कपिः मारुतबलः तं प्रहारम् अचिन्तयन् धूम्राक्षस्य शिरोमध्ये गिरिशृङ्गम् अपातयत् स विस्फारित सर्वाङ्गः गिरिशृङ्गेण ताडितः पपात सकसा भूमौ विकीर्ण इव पर्वतः धूम्राक्षं निगतं दृष्ट्वा हतशेषा निशाचराः त्रस्त्रापः विविशुः लङ्का वध्यमानाः प्लवङ्गमैः सतो पवनसुतः निगत्य शत्रून् शतजवहाः सरितश्च संविकीर्य रिपुवदजनितश्रमः महात्मा मुदम् अगमत कपिभिः सुपूज्यमानः इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 53 सर्गः सीतारामाभ्यां नमः 53 सर्गः धूम्राक्षं निगतं श्रुत्वा रावणः राक्षसेश्वरः क्रोधेन महता आविष्टः निःश्वसन् उरगः यथा दीर्घमुष्णं विनिश्वस्य क्रोधेन कलुषीकृतः अब्रवीत् राक्षसं क्रूरं वज्रदंश्रं महाबलं गच्छत्वं वीर निर्याहि राक्षसैः परिवारितः जहि दाशरथिं रामं सुग्रीवं वानरैः सह तथा इति उक्त्वा द्रुततरं मायावी राक्षसेश्वरः निर्जगाम बलैः सार्धं बहुभिः परिवारितः नगैः अश्वैः करैरुष्ट्रैः संयुक्तः सुसमाहितः पताकाध्वजचित्रैश्च बहुभिः समलङ्कृतः ततो विचित्रकेयूरमुकुटेन विभूषितः तनुत्रं च समावृत्य स धनुः निर्ययौ धृतं पताका अलङ्कृतं दीप्तं तप्तकाञ्चनभूषितं रथं प्रदक्षिणं कृत्वा सम् आरोहत् चमोपतिः दृष्टिभिः तोमरैश्चित्रैः श्लक्ष्णैश्च मुसलैः अपि बिन्दिपालैश्च चापैश्च शक्तिभिः पट्टिशैरपि खड्गैश्चक्रैः गदाभिश्च निशितैश्च परश्वदैः पदातयश्च निर्यान्ते विविधाः शस्त्रपाणयः विचित्रवाससः सर्वे दीप्ता राक्षसपुङ्गवाः गजा महोत्कटाः शूराः चलन्त इव पर्वताः ते युद्धकुशलाः गूढास्थोमर अङ्कुशपाणिभिः अन्ये लक्षणसंयुक्ताः शूरारूढा महाबलाः तद् राक्षसबलं सर्वं विप्रस्थितम् अशोभत प्रावृत्काले यथा मेघाः नर्दमाना स विद्युतः निःसृता दक्षिणद्वारात् अङ्गदः यत्र यूतपः तेषां निष्क्रममाणानाम् अशुभं सम् अजायत आकाशात् विगणात् तीव्रा उल्काश्च अभ्यपतन् तदा भवन्तः पावकज्वालाः शिवा घोरा वमाशिरे व्याहरन्त मृगा घोराः राक्षसां निधनं गत तदा सम् आपतन्तः योधाः तो प्रास्खलन् तत्र दारुणम् एतान् औत्पत्तिकान् दृष्ट्वा वज्रदंशः महाबलः धैर्यमालभ्य तेजस्वी निर्जगाम रणोत्सुकः तांस्तो विद्रवतो दृष्ट्वा वानराः जितकाशिनः प्रणयदुः सुमहानादान् दिशशब्देन पूरयन् ततः प्रवृतं तुमुलं हरीणां राक्षसैः सह घोराणां भीमरूपाणाम् अन्योन्यवधकाङ्क्षिणां निष्पतन्तः महोत्साहाः भिन्नदेह शिरोदराः रुधिर उच्चित सर्वाङ्गाः न्यपतन् धरणीतले केचित् अन्योन्यमासाद्य शूराः परिगबाहवः चिच्चिभो विविधान् शस्त्रान् समरेषु अनिवर्तिनः द्रुमाणां च शिलानां च शस्त्राणां चापि निस्वनः श्रूयते सुमहान् तत्र घोरः हृदयभेदनः रथनेमिस्वनः तत्र धनुषश्चापि घोरवत् शङ्खबेरे मृदङ्गानां बभूव तुमुलस्वनः केचिदस्त्राणि सन्त्यज्य बाहुयुद्धम् अकुर्वत तलैश्च चरणैश्चापि मुष्टिभिश्च द्रुमैरपि जानुभिश्च हताः केचित् भग्नदेहाश्च राक्षसाः शिलाभिः चूर्णिताः केचित् वानरैः युद्धदुर्मदैः वज्रदंशः वृषम्बाणैः रणे वित्रासयन् हरीन् चचारे लोकसंहारे पाशहस्त इव अन्तकः बलवन्तः अस्त्रविदुषः नानाप्रहरणा
रणे जग्नुः वानरसैन्यानि राक्षसाः क्रोधमूर्छिताः जग्ने तान् राक्षसान् सर्वान् दृष्टः वालिसुतः रणे क्रोधेन द्विगुण आविष्टः संवर्तक इव अनलः तान् राक्षसगणान् सर्वान् वृक्षमुद्यम्य वीर्यवान् अङ्गदः क्रोधतां राक्षसः सिंहक्षुद्रं मृगानिव चकारकदनं घोरं शक्रतुल्यपराक्रमः अङ्गद अभिहताः तत्र राक्षसाः भीमविक्रमाः विभिन्नशिरसः पेतुः निकृता इव पादपाः रथैः चित्रैः ध्वजैरश्वैः शरीरैः हरिरक्षसां रुधिर ओघेन सञ्चन्ना भूमिः भयकरी तदा हारकेयूरवस्त्रैश्च शस्त्रैश्च समलङ्कृता भूमिः भाति रणे तत्र शारदीव यथा निशा अङ्गदस्य च वेगेन तद्राक्षसबलं महत् प्राकम्पत तदा तत्र पवनेन अम्बुदो यथा इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये 53 सर्गः सीतारामाभ्यां नमः 54 सर्गः स्वबलस्य च घातेन अङ्गदस्य बलेन च राक्षसः क्रोधमाविष्टः वज्रदंशः महाबलः विस्फारि च धनुर्घोरं शक्र अशनिसमप्रभं वानराणाम् अनेकानि प्राकिरन् शरवृष्टिभिः राक्षसाश्चापि मुख्याः ते रथेषु समवस्थिताः नानाप्रहरणाः शूराः प्रायुध्यन्त तदारणे वानराणां च शूराः तु ते सर्वे प्लवगर्षवाः आयुध्यन्त शिलाहस्ताः समवेताः समन्ततः तत्र आयुधसहस्राणि तस्मिन् आयोधने भृशं राक्षसाः कपिमुख्येषु पातयान् चक्रिरे तदा वानराश्चैव रक्षसु गिरिवृक्षान् महाशिलाः प्रवीराः पातयामासुः मत्तवारणसन्निभाः शूराणां युध्यमानानां समरेषु अनिवर्तिनां तद्राक्षसगणानां च सुयुद्धं सम् अवर्तत प्राभिन्नशिरसः केचित् चिह्नैः पादैश्च बाहुभिः हरयः राक्षसाश्चैव शेरते गां समाश्रिताः कङ्कगृद्धबलाढ्याश्च गोमायुकुलसङ्कुलाः कबन्धानि सम् उत्पेतुः भीरूणां भीषणानि वै भुजपाणि शिरच्छिन्नाः छिन्नकायाश्च भूतले वानरा राक्षसाश्चापि निपेतुः तत्र भूतले ततो वानरसैन्येन हन्यमानं निशाचरं प्राभज्यत बलं सर्वं वज्रदंशस्य पश्यतः राक्षसान् भयवित्रस्तान् हनुमान् प्लवङ्गमैः दृष्ट्वा स रोषतां राक्षसः वज्रदंशः प्रतापवान् प्रविवेश दर्शपाणिः त्रासयन् हरिवाहिनीं शरैः विदारयामास कङ्कपत्रैः अजिग्मगैः बिभेदवानरान् तत्र सप्त 8 9 5 च विव्याद परमक्रुद्धः वज्रदंशः प्रतापवान् त्रस्ताः सर्वे हरिगणाः शरैः सङ्कृद्धदेहिनः अङ्गदं सम्प्रदावन्ति प्रजापतिमिव प्रजाः ततो हरिगणान् भग्नान् दृष्ट्वा वालिसुतस्तदा क्रोधेन वज्रदंष्ट्रं तम् उदैक्षत वज्रदंष्ट्रः अङ्गदश्च उभौ यो युध्येते परस्परं चेरतुः परमक्रुद्धौ हरिमत्तगजौ इव ततः शतसहस्रेण हरिपुत्रं महाबलं जगानमर्मदेशेषु शरैः अग्निशिकोपमैः रुधिर उच्छित सर्वाङ्गः वालिसोनुगो महाबलः चिक्षेप वज्रदंष्ट्राय वृक्षं भीमपराक्रमः दृष्ट्वा पतन्तं तं वृक्षं सम्भ्रान्तश्च राक्षसः चिच्छेद बहुदासोऽपि मतितः प्रापतद्भुवि तं दृष्ट्वा वज्रदंशस्य विक्रमं प्लवगर्षभः प्रगृह्य विपुलं शैलं चिक्षेप च ननाद च तम् आपतन्तं दृष्ट्वा स रथात् अवप्लुत्य वीर्यवान् गदापाणिः असम्भ्रान्तः पृथिव्यां समतिष्ठत अङ्गदेन शिलाक्षिप्ता गत्वा तु रणमूर्धिनि स चक्रकुबरं स अश्वं प्रममाथ रथं ततो अन्यत् शिखरं गृह्य विपुलं द्रुमभाषितं वज्रदंशस्य शिरसि पातयामास वानरः अभवत् शोणित उद्गारी वज्रदंशः सुमूर्छितः मुहूर्तम् अभवत् मूढः गदाम् आलिङ्ग्य निःश्वसन् स लब्धसज्ञः गतया वालिपुत्रम् अवस्थितं जगानपरमक्रुद्धः वक्षोदेशे निशाचरः गदां त्यक्त्वा ततस्तत्र मुष्टियुद्धम् अकुर्वत अन्योन्यं जग्नतुः तत्र तौ उभौ हरिराक्षसौ रुधिर उद्गारिणौ तौ प्रहारैः जनितश्रमौ बभूवतुः सुविक्रान्तौ अङ्गारकबुधौ इव ततः परमतेजस्वी अङ्गदः प्लवगर्षभः उत्पाट्य वृक्षं स्थितवान् आसीत् पुष्पैः फलैः युतः जग्राह च ऋषभं चर्म खड्गं च विपुलं शुभं किङ्किणीजालसञ्चन्नं चर्मणा च परिष्कृतं चित्रांश्च रुचिरान् मार्गान् चेरतुः कपिराक्षसौ जग्नतुश्च तदा अन्योन्यं नर्दन्तौ जयकाङ्क्षिणौ व्रणैः स अस्त्रैः
अशोभेतां पुष्पितौ इव किंशुकौ युद्धमानौ परिश्रान्तौ जानुभ्याम् अवनीं गतौ निमेषान्तरमात्रेण अङ्गदः कपिकुञ्जरः उदतिष्ठत् दीप्त अच्छः दण्डाहत इव उरगः निर्मलेन सुधौतेन खड्गेन अस्य महर्षिरः जगान वज्रदंशस्य वालिसूनुः महाबलः रुधिर उक्षिप्तगात्रस्य बभूव पतितं द्विधा तच्च तस्य परिताक्षं शुभं खड्गहतं शिरः वज्रदंशं हतं दृष्ट्वा राक्षसा भयमोहिताः त्रस्ता हि अभवत् रवं लङ्कां बध्यमानाः प्लवङ्गमैः विषण्णवदना दीनाः ह्रिया किञ्चित् अवाङ्मुखाः निहतं तं वज्रधरप्रतापवांसवालिसूनुः कपिसैन्यमध्ये जगामहर्षं महितो महाबलः सहस्रनेत्रः त्रिदशैः इव आवृतः। इत्यादि श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 54 सर्गः। सीतारामाभ्यां नमः। पञ्चपञ्चाशत् सर्गः। वज्रदंशं हतं श्रुत्वा वालिपुत्रेण रावणः बल अध्यक्षम् उवाच इदं कृत अञ्जलिम् उपस्थितं शीघ्रं निर्यान्तु दुर्दर्शाः राक्षसा भीमविक्रमाः अकम्पनं पुरस्कृत्य सर्वशास्त्रकोविदं येष शास्ता च गोप्ता च नेता च युधि सत्तमः भूतिकामश्च मे नित्यं च समरप्रियः येष जेष्यति काकुस्थौ सुग्रीवं च महाबलं वानरांश्च अपरान् घोरान् हनिष्यति स न संशयः परिगृह्य स तम् आज्ञां रावणस्य महाबलः बलं सम्प्रेरयामास तदा लघुपराक्रमः ततो नानाप्रकरणाः भीमाक्षाः भीमदर्शनाः निष्पेतु राक्षसा मुख्याः बल अध्यक्ष प्रचोदिताः रथमास्थाय विपुलं तप्तकाञ्चनभूषणं मेघ आबौ मेघवर्णाश्च मेघस्वन महास्वनः राक्षसैः संवृतः घोरैः तदा निर्यान्ति अकम्पनः न हि कम्पयितुं शक्यः सुरैः अपि महामृदे अकम्पनः ततस्तेषाम् आदित्य इव तेजसा तस्य निर्धावमानस्य संरद्धस्य युयुत्सया अकस्माद्दैन्यम् आगमत् हयानां रथवाहिनां विस्फुरन्नयनं च अस्य सव्यं युद्ध अभिनन्दिनः विवर्णः मुखवर्णश्च गद्गदश्च अभवत्स्वनः अभवत्सु दिने काले दुर्दिनं रुचमारुतम् ऊचुः खगमृगाः सर्वे वाचः क्रूराभयावहाः स सिंह उपचितस्कन्धः शार्दूलसमविक्रमः तान् उत्पातान् अचिन्त्य एव निर्जगाम रणाजिरं तथा निर्गच्छतः तस्य राक्षसः सह राक्षसैः बभूव सुमहान् नादः शोभयन्निव सागरं तेन शब्देन वित्रस्ताः रवणराणामः चमु द्रुमशैलप्रकाराणां योद्धुं उपतिष्ठिताम् एतेषां युद्धं महारौद्रं सञ्जज्ञे कपिराक्षसां रामरावणयोः अर्थे अभित्यक्तदेहिनः सर्वे हि अतिबलाः शूराः सर्वे पर्वतसन्निभाः हरयः राक्षसाश्चैव परस्परजिगांसया तेषां विनर्दतां शब्दः संयुगे अतितरस्विनां शुश्रुवे सुमहान् कोपात् अन्योन्यम् अभिगर्जतां रजश्च अरुणवर्णाभं सुभीमम् अभवत् भृशम् उद्धृतं हरिरक्षोभिः संवरोध दिशो दश अन्योन्यं रजसा तेन कौशेय उद्धत पाण्डुना संवृत्तानि च भूतानि ददृशुः न रणाजिरे न द्विजगन पताका वा चर्म वा तुरगो वा अपि वा आयुधं स्यन्दनो वापि ददृशे तेन रेणुना शब्दश्च सुमहान् तेषां नर्दताम् अभिधावतां श्रूयते तुमलः युद्धे न रूपाणि चकाशिरे हरीनेव सुसंवृष्टाः हरयः जगृहुः आहवे राक्षसांशापि निजगृहुः तिमिरे तदा ते परांश विनिघ्नन्तः स्वांश्च वानरराक्षसाः रुधिर आर्द्रां तदा चक्रुः महीं पक्कानुलेपनां ततस्तु रुधिर ओगेण सिक्तं हि अपगतं रजः शरीरवशसङ्कीर्णाः बभूव च वसुन्धरा द्रुमशक्तिगदाप्रासैः शिलापरिगतोमरैः
राक्षसा हरयः तूर्णं जग्नुः अन्योन्यमोजसा बाहुभिः परिग आकारैः युध्यन्तः पर्वतोपमान् हरयः भीमकर्माणः राक्षसान् जग्नुः आहवे राक्षसाः तु अभिसंक्रुद्धाः प्रासतोमरपाणयः कपि निजग्निरे तत्र शस्त्रैः परमदारुणैः अकम्पनः सुसंकृतः राक्षसानां समूपतिः संहर्षयति तान् सर्वान् राक्षसान् भीमविक्रमान् हरयस्सु अपि रक्षांसि महाद्रुमं महा अश्मभिः विधारयन्ति अभिक्रम्य शस्त्राणि आच्छिद्य वीर्यतः एतस्मिन्नन्तरे वीराः हरयः कुमुदो नलः मैन्दश्च दिविदश्च क्रुद्धाः चक्रुः वेगम् अनुत्तमं ते तु वृक्षैः महावीराः राक्षसानां चमूमुखे खदनं सुमहच्चक्रुः लीलया हरिपुङ्गवाः ममन्तु राक्षसान् सर्वे नानाप्रकरणैः भृशम् इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 55 सर्गः सीतारामाभ्यां नमः 55 सर्गः तद्दृष्ट्वा सुमहत्कर्म कृतं वानरसत्तमैः क्रोधम् आहारयामास युधि तीव्रम् अकम्पनः क्रोधमूर्छितरूपस्तु दुन्वन् परमकार्मुकं दृष्ट्वा तु कर्मशत्रूणां सारथिं वाक्यमब्रवीत् तत्र एव तावत् त्वरितः रथं प्रापय सारथे एते च बलिनः घ्नन्ति सुबहून् राक्षसान् रणे एते च बलवन्तः वा भीमकोपाश्च वानराः द्रुमशैलप्रकरणाः तिष्ठन्ति प्रमुखे मम एतान् निहन्तुमिच्छामि समरश्लाघिनः हि अहम् एतैः प्रमुदितं सर्वं राक्षसां दृश्यते बलं ततः प्रचलित अश्वेन रथेन रथिनाम्बरः हरीन् अभ्यपतत् दूरात् शरजालैः अकम्पनः न स्थातुं वानराः शेकुः किं पुनः योद्धुमाहवे अकम्पनशरैः भग्नाः सर्व एव अभिदुद्रुवुः तान् मृत्युवशम् आपन्नान् अकम्पनशर अनुगान् समीक्ष्य हनुमान् ज्ञातीन् उपतस्ते महाबलः तं महाप्लवकं दृष्ट्वा सर्वे ते प्लवगर्षभाः समेते समरे वीराः सम्मृष्टाः पर्यवारयन् व्यवस्थितं हनुमन्तं ते दृष्ट्वा प्लवगर्षभाः बभूवुः बलवन्तः हि बलवन्तम् उपाश्रिताः अकम्पनः तु शैलाभं हनुमन्तम् अवस्थितम् महेन्द्र इव दाराभिः शरैः अभिववर्षः अचिन्तयित्वा बाणौगान् शरीरे पातितान् कपिः वद अर्थाय मनो दद्रे महाबलः स प्रहस्य महातेजा हनुमान् मारुतात्मजः अभिदुद्राव दद्रक्षः कम्पयन्निव मेदिनीं तस्य अथ नर्दमानस्य दीप्यमानस्य तेजसा बभुव रूपं दुर्दर्शं दीप्तस्य इव विभावसोः आत्मानं तु अप्रहरणं ज्ञात्वा क्रोधसमन्वितः शैलमुत्पाटयामास वेगेन हरिपुङ्गवः गृहीत्वा सुमहाशैलं पाणिना एकेन मारुतिः स विनद्य महानादं रामयामास वीर्यवान् ततस्तम् अभिदुद्राव राक्षसेन्द्रम् अकम्पनं पुराहीनमुचिं सङ्ख्ये वज्रेण एव पुरन्दरः अकम्पनः तु तद्दृष्ट्वा गिरिशृङ्गं समुद्यतं दूरादेव महाबाणैः अर्धचन्द्रैः व्यधारयत् तं पर्वत अग्रम् आकाशे क्षोभाणविदारितं विकीर्णं पतितं दृष्ट्वा हनुमान् क्रोधमूर्छितः सः अश्वकर्णं समासाद्य रोषदर्पान्वितः हरिः तूर्णमुत्पाटयामास महागिरिम् इव उश्रितं तं गृहीत्वा महास्कन्दं सः अश्वकर्णमहाद्युतिः प्रगृह्य परया प्रीत्या भ्रामयामास संयुगे प्रधावन् ऊर्वेगेन बभञ्ज तरसाद्रुमान् हनुमान् परमक्रुद्धः चरणैः धारयन्महीं गजांश स गज आरोहान् स रथान् रथिनः तथा जगान् हनुमान् धीमान् राक्षसांश पदादिगान् तम् अन्तकमिव क्रुद्धं सद्रुमं प्राणहारिणं हनुमन्तम् अभिप्रेक्ष्य राक्षसा विप्रदुद्रुवुः तम् आपतन्तं संक्रुद्धं राक्षसानां भयावहं ददर्श अकम्पनः वीरः चक्षुक्षोभ च ननाद च स चतुर्दशभिः बाणैः निशितैः देहधारणैः निर्बिभेद महावीर्यं हनुमन्तम् अकम्पनः स तथापि प्रकीर्णस्तु नाराचैः शितशक्तिभिः हनुमान् ददृशे वीरः प्ररूढ इव सानुमान् वीरराज महावीर्यः महाकायः महाबलः पुष्पित अशोकसङ्काशः विधूम इव पावकः ततो अन्यं वृक्षम् उत्पाट्य कृत्वा वेगम् अनुत्तमं शिरस्य अभिजगान आशु राक्षसेन्द्रमकम्पनं स वृक्षेण हतः तेन स क्रोधेन महात्मना राक्षसगवानरेन्द्रेण पपात च ममार च तं दृष्ट्वा निहतं भूमौ राक्षसेन्द्रम् अकम्पनं
व्यथिता राक्षसाः सर्वे क्षितिकम्पैवद्रुमाः त्यक्तप्रकरणाः सर्वे राक्षसाः ते पराजिताः लङ्काम् अभिययुः त्रासात् वानरैः तैः अभिद्रुताः ते मुक्तकेशाः सम्भ्रान्ताः भग्नमानाः पराजिताः भयात् श्रमजलैः अङ्गैः प्रस्रवद्भिः द्विदुद्रुवुः अन्योन्यमे प्रमथ्नन्तः विविशुः नगरं भयात् पृष्ठतस्ते तु सम्मूढाः प्रेक्षमाणा मुहुर्मुहुः तेषु लङ्कां प्रविष्टेषु राक्षसेषु महाबलाः समेत्य हरयः सर्वे हनुमन्तम् अपूजयन् सोऽपि प्रवृद्धः तान् सर्वान् हरीन् सम्प्रति अपूजयत् हनुमान् सत्त्वसम्पन्नः यथार्हम् अनुकूलतः विनेदुश्च यथा प्राणं हरयः जितकाशिनः चक्रुषुश्च पुनस्तत्र सप्राणान् एव राक्षसान् स वीरशोभाम् अभजन्महाकपिः समेत्य रक्षांसि निगत्य मारुतिः महासुरं भीमम् अमित्रनाशनं विष्णुः यथा एव उरुबलं चमूमुखे अपूजयन् देवगणाः तदा कपिं स्वयं च रामो अतिबलश्च लक्ष्मणः तथैव सुग्रीवमुखाः प्लवङ्गमाः विभीषणश्चैव महाबलस्तथा इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 56 सर्गः सीतारामाभ्यां नमः 57 सर्गः अकम्पनवदं श्रुत्वा क्रुद्धः वै राक्षसेषुरः किञ्चिद्दीनमुखश्चापि सचिवान् तान् उदैक्षत स तु ध्यात्वा मुहूर्तं तु मन्त्रिभिः संविचार्य च ततस्तु रावणः पूर्वदिवसे राक्षसाधिपः पुरीं पर्ययौ लङ्कां सर्वान् गुल्मान् अवेक्षितुं तां राक्षसगणैः गुप्तां गुल्मैः बहुभिः आवृतां ददर्श नगरीं राजा पताका ध्वजमालिनी रुद्धां तु नगरीं दृष्ट्वा रावणः राक्षसेषुरः उवाच आत्महितं काले प्रहस्तं युद्धकोवितं पुरस्य उपनिविष्टस्य सहसा पीडितस्य न अन्य युद्धात् प्रपश्यामि मोक्षं युद्धविशारद अहं वा कुम्भकर्णो वा त्वं वा सेनापतिः मम इन्द्रजित्वा निकुम्भो वा वहेयुः भारम् ईदृशं स त्वं बलम् अतः शीघ्रमादाय परिगृह्य च विजयाय अभिनिर्याहि यत्र सर्वे वनौकसः निर्याणात् एव तूर्णं च चलिता हरिवाहिनी नर्दतां राक्षसेन्द्रेणां श्रुत्वा नादं द्रविष्यति चपला हि अविनीताश्च चलचित्ताश्च वानराः न सहिष्यन्ति ते नादं सिंहनादमिव द्विपाः विद्रुते च बले तस्मिन् रामः सौन्द्रिणा सह आवशः ते निरालम्बः प्रहस्त वशं येष्यति आपत्संशयिता श्रेयः न अत्र निस्संशयीकृता प्रतिलोम अनुलोमं वा यत्तु नः मन्यसे हितं रावणेन एव मुक्तस्तु प्रहस्तः वाहिनीपतिः राक्षसेन्द्रम् उवाच इदम् असुरेन्द्रम् इव उशना राजन्मन्त्रितपूर्वं नः कुशलैः सह मन्त्रिभिः विवादश्चापि नः वृत्तः समवेक्ष्य परस्परं प्रदानेन तु सीतायाः श्रेयः व्यवसितां मया अप्रदाने पुनः युद्धं दृष्टमेव तथैव नः सो अहं दानैश्च मानैश्च सततं पूजितः त्वया सान्त्वैश्च विविधैः काले किं न कुर्यां हितं तव न हि मे जीवितं रक्ष्यं पुत्रधनानि च त्वं पश्य मां जुहूषन्तं त्वदर्थे जीवितं युधि एवमुक्त्वा तु भर्तारं रावणं वाहिनीपतिः उवाच इदं बल अध्यक्षान् प्रहस्तः पुरतस्थितान् समानयत मे शीघ्रं राक्षसानां महाबलं मद्बाणानां तु वेगेन हतानां च रणाजिरे अद्य तृप्यन्तु मांस अदाः पक्षिणः काननौकसां तस्य तद्वचनं श्रुत्वा बल अध्यक्षाः महाबलाः फलम् उद्योजयामासतुः तस्मिन् राक्षसमन्दिरे सा बभुव मुहूर्तेन भीमैः नानाविध आयुधैः लङ्का राक्षसवीरैः तैः गजैः इव समाकुला हुताशनं तर्पयतां ब्राह्मणांश्च नमस्यताम् आज्यगन्धप्रतिवहः सुरभिर्मारुतो ववौ सजश्च विविध आकाराः जगृहुस्तु अभिमन्त्रिताः सङ्ग्रामसज्जाः समृष्टाः धारयन् राक्षसाः तदा स धनुष्काः कवचिनः वेगादाप्लुत्य राक्षसाः रावणं प्रेक्ष्य राजानं प्रहस्तं पर्यवारयन् अथ आमन्त्रयतु राजानं बेरीमाहत्य भैरवाम् आरुरोह रथं युक्तः प्रहस्तः सज्जकल्पितं
हयैः महाजवैः युक्तं सम्यक् सूतं संयतं महाजलदनिर्घोषं साक्षात् चन्द्रार्कभास्वरम् उरगध्वजदुर्दर्शं सुवरूतं उपस्करं सुवर्णजालसंयुक्तं प्रहसन्तम् इव श्रिया ततस्तं रथम् आस्थाय रावण अर्पितशासनः लङ्काया निर्ययौ तूर्णं बलेन महतावृतः ततो दुन्दुभिनिर्घोषः पर्जन्यनिनदोपमः वादित्राणां च निनदः पूरयन्निव मेदिनी शुश्रुवे शङ्खशब्दश्च प्रयाते वाहिनीपतौ नदन्तः स्वरान् घोरान् राक्षसाः जग्मुः अग्रतः भीमरूपा महाकायाः प्रहस्तस्य पुरस्सराः नरान्तकः कुम्भकनुः महानादः उन्नतः प्रहस्तसचिवाः हि एते निर्ययुः परिवार्यतं व्यूढेन एव सुघोरेण पूर्वद्वारात् स निर्ययौ गजयूतनिकाशेन बलेन महतावृतः सागरप्रतिम ओगेन वृतः तेन बलेन सः प्रहस्तः निर्ययौ क्रुद्धः काल अन्तकय यमोपमः तस्य निर्याणघोषेण राक्षसानां च नर्दतां लङ्कायां सर्वभूतानि विनेदुः विकृतैस्वरैः वमन्त्यः पावगज्ज्वालाः शिवा घोराववाशिरे अन्तरिक्षात् पपात उल्काः वायुश्च परुषम्भवौ अन्योन्यम् संरब्धाः ग्रहाश्च न चकाशिरे मेघाश्च करनिर्घोषाः रथस्य उपरि रक्षसः ववर्षु रुधिरं च अस्य शिशिचुः च पुरस्सरान् केतुमूर्धनि गृध्रस्तो विलीनः दक्षिणामुखः नदन् उभयतः पार्श्वं समग्रां श्रियम् आहरत् सारथेः बहुशश्च अस्य सङ्ग्रामम् अवगाहतः प्रथोदः न्यपतद् हस्तात् सूतस्य हयसादिनः निर्याणश्रीश्च या च स्यात् भास्वरा च सुदुर्लभा सा ननाश मुहूर्तेन समे च स्खलिताः हयाः प्रहस्तं तं हि निर्यान्तं प्रख्यात गुणपौरुषं युधि नानाप्रकरणाः कपिसेना अभ्यवर्तत अथ घोषः सुतुमुलः हरीणां समजायत वृक्षान् आरुजतां चैव गुर्वीः वै गृह्णतां शिलाः नदतां राक्षसानां च वानराणां च गर्जताम् उभे प्रमुदिते सैन्ये रक्षो गणवनौकसां वेगितानां समर्थानाम् अन्योन्यवधकाङ्क्षिणां परस्परं च आह्वयतां निनादः श्रूयते महान् ततः प्रहस्तः कपिराजवाहिनीम् अभिप्रतस्ते विजयाय दुर्मतिः विवृद्धवेगांश्च विवेशतां च मुं यथा मुमूर्षुः शलभः विभावसु इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 57 सर्गः सीतारामाभ्यां नमः 58 सर्गः ततः प्रहस्तं निर्यान्तं दृष्ट्वा रणकृत्थ उद्यमम् उवाच सस्मितं रामः विभीषणम् अरिन्दमः क एष सुमहाकायः बलेन महतावृतः आगच्छति महावेगः किं रूप बलपौरुषः आचक्ष्व मे महाबाहो वीर्यवन्तं निशाचरं राघवस्य वचः श्रुत्वा प्रत्युवाच विभीषणः एष सेनापतिः तस्य प्रहस्तः नाम राक्षसः लङ्कायां राक्षसेन्द्रस्य त्रिभागबलसंवृतः वीर्यवान् अस्त्रवित् शूरः सुप्रख्यातपराक्रमः ततः प्रहस्तं निर्यान्तं भीमं भीमपराक्रमं गर्जन्तं सुमहाकायं राक्षसैः अभिसंवृतं ददर्श महती सेना वानराणां बलीयसाम् अभिसञ्जातघोषाणां प्रहस्तम् अभिगर्जताम् खड्गशक्तिरुष्टिशूलाश्च बाणानि मुसलानि च गदाश्च परिगाः प्रासाः विविधाश्च परश्वदाः धनूंषि च विचित्राणि राक्षसानां जयेशिनां प्रगृहीतानि अराजन्त वानरान् अभिधावतां जगृहुः पादपांशापि पुष्पितांस्तु गिरींस्तथा शिलाश्च विपुला दीर्घाः योद्धुकामाः प्लवङ्गमाः तेषाम् अन्योन्यमासाद्य सङ्ग्रामः सुमहानभूत् बहूनाम् अश्मवृष्टिं च शरवर्षं च वर्षतां बहवः राक्षसाः युद्धे बहून् वानरपुङ्गवान् वानराः राक्षसांशापि निजग्नुः बहवः बहून् शूलैः प्रमथिताः केचित् तु परम आयुधैः परिगैराहताः केचित् छिन्नाः परश्वदैः निर्श्वासाः पुनः केचित् पतिता जगतीतले विभिन्नहृदयाः केचित् इषु सन्धानसाधिताः केचित् द्विधाकृताः खड्गैः स्वरन्तः पतिता भुवि वानरा राक्षसैः शूरैः पार्श्वतश्च विदारिताः वानरैश्चापि संक्रुद्धैः राक्षस ओगाः समन्ततः पादपैर्गिरिशृङ्गैश्च सम्पिष्टाः वसुधातले वज्रस्पर्शतलैः हस्तैः मुष्टिभिश्च हताभृशं वमन् शोणितम् आस्येभ्यः विशीर्ण दशन ईक्षणाः
आर्तस्वनं च स्वनतां सिंहनादं च नर्दतां बभूव तुमुलः शब्दः हरीणां रक्षसामपि वानरा राक्षसाः क्रुद्धाः वीरमार्गम् अनुवृताः विवृत्तवदनाः क्रूराः चक्रुः कर्माणि अभीतवत् नरान्तः कुम्भहनुः महानादः समुन्नतः एते प्रहस्तसचिवाः सर्वे जगनुः वनौकसः तेषां निपतितां शीघ्रं निघ्नतां चापि वानरान् द्विविधः गिरिशृङ्गेण जगान एकं नरान्तकं दुर्मुखः पुनरुत्थाय कपिः सुविपुलद्रुमं राक्षसां क्षिप्रहस्तं तु समुन्नतम् अपोतयत् जाम्बवांस्तु सुसंक्रुद्धः प्रगृह्य महतीं शिलां पातयामास तेजस्वी महानादस्य वक्षसि अथ कुम्भहनुः तत्र तारेण आसाद्य वीर्यवान् वृक्षेण महता सद्यः प्राणान् त्याजयत् रणे अमृष्यमाणाः तत्कर्म प्रकस्तः रथमास्थितः चकारकदनं घोरं धनुष्पाणिः वनौकसाम् आवर्त इव सञ्जज्ञे सेनयोः उभयोः तदा क्षुभितस्य अप्रमेयस्य सागरस्य इव निस्वनः महताहीशर ओगेन राक्षसः रणदुर्मदः अर्दयामास संक्रुद्धः वानरान् परम आहवे वानराणां शरीरैः तु राक्षसानां च मेदिनी बभूव अतिचिता घोरैः पर्वतैरिव संवृता सा मही रुद्र ओगेन प्रच्छन्ना सम्प्रकाशते सञ्चन्ना माधवेमासि पलाशैः इव पुष्पितैः हतवीरवोगवप्रां तु भग्न आयुध महाद्रुमां शोणित ओग महातोयां यमसागरगामिनीं यकृत्प्लीह महापङ्कां विनिकीर्ण आन्त्रशैवलां भिन्नकाय शिरोमीनाम् अंग अवयव शाद्वलां ग्रद्रहंसवराकीर्णां कङ्कसारससेवितां मेदफेन समाकीर्णाम् आर्तस्थनित निस्वनां तां कापुरुषदुस्तारां युद्धभूमिमयीं नदीमिव घन अपाये हंससारससेवितां राक्षसा कपिमुख्याः तेरुहूतां दुस्तरां नदीं यदा पद्मरजोद्वस्तां नलिनीं गजयूतपाः ततप्सृजन्तं बाण ओगान् प्रहस्तं स्यन्दने स्थितां ददर्श तरसा नीलः विदमन्तं प्लवङ्गमान् उद्धूत इव वायुः के महद अभ्रबलं बलात् समीक्ष्य अभिद्रुतं युद्धे प्रहस्तः वाहिनीपतिः रथेन आदित्यवर्णेन नीलमेव अभिदुद्रुवे स धनुर्धन्विनां श्रेष्ठः विकृष्य परम आहवे नीलाय व्यसृजत् बाणान् प्रहस्तः वाहिनीपतिः ते प्राप्य वशिका नीलं विनिर्भिद्य समाहिताः महीं जग्मुः महावेगाः रोषिता इव पन्नगाः नीलः शरैः अभिगतः निशितैः ज्वलनोपमैः स तं परमदुर्दर्शम् आपतन्तं महाकपिः प्रहस्तं ताडयामास वृक्षमुत्पाट्य वीर्यवान् स तेन अभिगतः क्रुद्धः नर्दन् राक्षसपुङ्गवः ववर्षशरवर्षाणि प्लवङ्गानां चमोपतौ तस्य बाणगणाने एव राक्षसस्य दुरात्मनः अपारयन् वारयितुं प्रत्यगृह्णन् निमीलितः यथा एव गोवृषः वर्षं शारदं शीघ्रमागतम् एवमेव प्रहस्तस्य शरवर्षान् दुरासदान् निमीलिताक्षः सहसा नीलः सेहे दुरासदान् रोषितः शरवर्षेण सालेन महता महान् प्रजगानः यान्नीलः प्रहस्तस्य महाबलः ततो रोषपरीतात्मा धनुः तस्य दुरात्मनः बभञ्ज तरसा नीलः ननाद च पुनः पुनः विधनुः सकृतस्तेन प्रहस्तः वाहिनीपतिः प्रगृह्य मुसलं घोरं स्यन्दनात् अवपुप्लुवे तौ उभौ वाहिनी मुख्यौ जातवैरौ तरस्विनौ सितौ सिक्त अंगौ प्रभिन्नौ इव कुञ्जरौ उल्लिकन्तौ सुतीक्ष्णाभिः दंष्ट्राभिः इतरेतरं सिंहशार्दूलसदृशौ सिंहशार्दूलचेष्टितौ विक्रान्तविजयौ वीरौ समरेषु अनिवर्तिनौ काङ्क्षमाणौ यशस्प्राप्तुं वृत्रवासवयोरिव आजगान तदा नीलं ललाटे मुसलेन सह प्रहस्तः परम आयत्तः ततः सुस्रावशोणितं ततः शोणितदिग्धाङ्गः प्रगृह्य च महातरुं प्रहस्तस्य उरसि क्रुद्धः विससर्ज महाकपिः तम् अचिन्त्य प्रहारं स प्रगृह्य मुसलं महत् अभिदुद्राव बलिनं बलात् नीलं प्लवङ्गमं
तम् उग्रवेगं संरब्धम् आपतन्तं महाकपिः ततः सम्प्रेक्ष्य जग्राह महावेगः महाशिलां तस्य युद्ध अभिकामस्य मृदे मुसलयोधिनः प्रहस्तस्य शिलां नीलः मूर्ध्नि तूर्णम् अपातयत् नीलेन कपिमुख्येन विमुक्ता महती शिला बिभेद बहुधा घोरा प्रहस्तस्य शिरः तदा स गत असुः गतश्रीकः गतसत्त्वः गत इन्द्रियः पपातसहसा भूमौ छिन्नमूलौ इव द्रुमः विभिन्नशिरसः तस्य बहु शुश्रावशोणितं शरीरादपि शुश्राव गिरेः प्रस्रवणं यथा हते प्रहस्ते नीलेन तद अकम्प्यं महाबलं राक्षसानाम् अहृष्टानां लङ्काम् अभिजगामः न शेकुः सम अवस्थातुं निहते वाहिनीपतौ सेतुबन्धं समासाद्य विशीर्णं सलिलं यथा हते तस्मिन् चमूमुख्ये राक्षसाः ते निरुद्यमाः रक्षपतिग्रहं गत्वा ध्यानमूकत्वम् आगताः प्राप्ता शोकार्णवं तीव्रं विसज्ञाः इव ते अभवन् ततस्तु नीलः विजयी महाबलः प्रशस्यमानः सुकृतेन कर्मणा समेत्य रामेण सलक्ष्मणेन प्रहृष्टरूपस्तु बभूव यूतपः इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 58 सर्गः सीतारामाभ्यां नमः 59तमः सर्गः तस्मिन् हते राक्षसैन्यपाले प्लवङ्गमानां वृषभेण युद्धे भीमायुधं सागरवेगतुल्यं विदुद्रुवे राक्षसराजसैन्यं गत्वा तु रक्षोधिपतेः शशंसुः सेनापतिं पावकसूनुशस्तं तच्चापि तेषां वचनं निशम्य रक्षोधिपः क्रोधवशं जगाम सङ्ख्ये प्रहस्तं निगतं निशम्य क्रोधार्तितः शोकपरीतचेताः उवाच तान् राक्षसयूतमुख्यान् इन्द्रः यथा निर्जरयूतमुख्यान् न अवज्ञारिपवेकार्या यैः इन्द्रबलसाधनः सूदितः सैन्यपालः मे स अनुयात्रः स कुञ्जरः सोऽहं नृपुर्विनाशाय विजयाय अविचारयन् स्वयमेव गमिष्यामि रणशीर्षं तद् अद्भुतम् अद्य तद्वानर अनीकं रामं च सकलक्ष्मणं निर्दहिष्यामि बाणवोगैः वनं दीप्तैरिव अग्निभिः अद्य सन्तर्पयिष्यामि पृथिवीं कपिशोणितैः स एव मुक्त्वा ज्वलनप्रकाशं रतं तुरङ्ग उत्तम राजियुक्तं प्रकाशमानं वपुषा ज्वलन्तं सम् आरुरोह अमरराजशत्रुः स शङ्खबेरी पणवप्रणादैः आस्फोटित श्वेडित सिंहनादैः पुण्यैस्तवैश्च चापि सुपूज्यमानः तदा ययौ राक्षसराजमुख्यः स शैलजीमूतनिकाशरूपैः मांस अशनैः पावकदीप्तनेत्रैः भवौ वृतः राक्षसराजमुख्यः भूतैः वृतः रुद्र इव अमरेशः ततो नगर्याः सहसा महौजसा निष्क्रम्य तद् वानरसैन्यमुग्रं महार्णव अभ्रस्थनितं ददश समुद्यतं पादपशैलहस्तं तद्राक्षस अनीकम् अतिप्रचण्डम् आलोक्य रामः भुजगेन्द्रबाहुः विभीषणं शस्त्रभृतां वरिष्ठम् उवाच सेना अनुगत पृथुश्री नानापताकाध्वजछत्रजुष्टं पास असि शूल आयुध शस्त्रजुष्टं कस्य इदम् अक्षोभ्यम् अभीरुजुष्टं सैन्यं महेन्द्रं महेन्द्र उपमनागजुष्टं ततस्तु रामस्य निशम्य वाक्यं विभीषणः शक्रसमानवीर्यः शशंस रामस्य बलप्रवेकं महात्मनां राक्षसपुङ्गवानां यो असौ गजस्कन्दगतः महात्मा नवोदित अर्कोपम ताम्रवक्त्रः सङ्कम्पयन्नागशिरो अभ्युपैति हि अकम्पनं तु येनम् अवेहि राजन् यो असौ रतस्तः मृगराजकेतुः दुन्वन्दनुः शक्रधनुप्रकाशं करीव भाति उग्रविवृत्तदंशः स इन्द्रजित् नाम वरप्रदानः यश्च एष विन्द्यास्थमहेन्द्रकल्पः धन्वीरतस्तः अतिरतः अतिवीरः विस्फारयन् चापमतुल्यमानं नाम्ना अतिकायः अतिविवृद्धकायः यो असौ नवार्क उदितताम्रचक्षुः आरुह्य घण्टानिनदप्रनादं गजं करं गर्जति वै महात्मा महोदरो नाम स एष वीरः यो असौ हयं काञ्चनचित्रभाण्डम् आरुह्य सन्ध्या अभ्रगिरिप्रकाशं प्रासं समुद्यम्य मरीचिनद्धं पिशाच एष
अशनितुल्यवेगः यश्च एष शूलं निशितं प्रगृह्य विद्युत्प्रभं किङ्कर वज्रवेगं वृषेन्द्रमास्थाय शशिप्रकाशम् आयाति यो असौ त्रिशिरा यशस्वी असौ च जीमूतनिकाशरूपः कुम्भः पृथुव्यूढसुजातवक्षाः समाहितः पन्नगराजकेतुः विस्वारयन् याति धनुर्विदुन्वन् यश्च एष जाम्बूनद वज्रजुष्टं दीप्तं सधूमं परिगं प्रगिह्य आयाति रक्षोबलकेतुभूतः यो असौ निकुम्भः अद्भुतघोरकर्मा यश्च एष चाप असिशर ओगजुष्टं पताकिनं पावकदीप्तरूपं रथं समास्ताय विभाति उग्रः नरान्तक असौ नगशृङ्गयोधि यश्च एष नानाविधघोररूपैः व्याघ्र उष्ट्रनाग इन्द्रमृगा अश्ववक्त्रैः भूतैर्वृतः भाति विवृत्तनेत्रैः यो असौ सुराणामपि दर्पहन्ता यत्र एतदिन्दुप्रतिमं विभाति चित्रं सितं सूक्ष्म शलाकम् अग्रयम् अत्र एष रक्षोधिपतिर्महात्मा भूतैर्वृतः रुद्र इव अवभाति असौ किरीटी चलकुण्डल आस्यः नगेन्द्रविद्योपम भीमकायः महेन्द्रवैवस्वतदर्पहन्ता रक्षोधिपः सूर्य इव अवभाति प्रतिवाच ततो रामः विभीषणमरिन्दमः अहो दीप्तमहातेजा रावणः राक्षसेश्वरः आदित्य इव दुष्प्रेक्ष्यः रश्मिभिः भाति रावणः न व्यक्तं लक्ष्ये हि अस्य रूपं तेजस्समावृतं देवदानववीराणां वपुः न एवं विधं भवेत् यादृशं राक्षसेन्द्रस्य वपुः एतद्विराजते सर्वैः पर्वतसङ्काशाः सर्वे पर्वतयोधिनः सर्वे दीप्त आयुधधराः योधाः तस्य महात्मनः विभाति राक्षसराजो असौ प्रदीप्तैः भीमदर्शनैः भूतैः परिवृतः तीक्ष्णैः देहवद्भिः इव अन्तकः दृष्ट्या अयम् अद्य पापात्मा मम दृष्टिपथं गतः अद्य क्रोधं विमोक्ष्यामि सीताहरणसम्भवम् एवमुक्त्वा ततो रामः धनुरादाय वीर्यवान् लक्ष्मण अनुचरः तस्थौ समुद्धृत्य शरोत्तमं ततः स रक्षोधिपतिर्महात्मा रक्षांसि तानि आह महाबलानि द्वारेषु चर्याग्रह गोपुरेषु सुनिर्वृतान् तिष्ठत निर्विशङ्काः इह आगतं मां सहितं भवद्भिः वनौकसच्छिद्रमिदं विदित्वा शून्यां पुरीं दुष्प्रसहां प्रमथ्य प्रदर्शयेयुः सहसा समेताः विसर्जयित्वा सशिवान् ततस्तान् गतेषु रक्षसु यथा नियोगं व्यधारयद् वानरसागर ओघं महाजशः पूर्णम् इव अर्णवोगं तमापतन्तं सहसा समीक्ष्य दीप्तयिषु चापं युधिराक्षसेन्द्रं महत्समुत्पाट्य महीधर अग्रं दद्दुद्रावरक्षोधिपतिं हरीशः तच्छैलशृङ्गं बहुवृक्षसानुं प्रगृह्य चिक्षेप निशाचराय तमापतन्तं सहसा समीक्ष्य चिच्छेदबाणैः तपनीयपुङ्कैः तस्मिन् प्रवृद्ध उत्तमसानुवृक्षे शृङ्गे विदीर्णे पतिते पृथिव्यां महा अहिकल्पं शरमन्तक आभं समाददे राक्षसलोकनाथः सतं गृहीत्वा अनिलतुल्यवेगं स विस्फुलिङ्ग ज्वलनप्रकाशं बाणं महेन्द्र अशनितुल्यवेगं चिक्षेप सुग्रीवपदाय रुष्टः स सायकः रावणबाहुमुक्तः शक्र अशनिप्रख्यवपुप्रकाशं सुग्रीवमासाद्य बिभेदवेगात् गुह ईरिता क्रौञ्चमिव उग्रशक्तिः सायकार्थः विपरीतचेताः कूजन् पृथिव्यां निपपात वीरः तं वीक्ष्य भूमौ पतितं विसज्ञं नेदुः प्रकृष्टाः युधियातु दानाः ततो गवाक्षः गवयः सुषेण अथ ऋषभः ज्योतिमुखः नलश्च शैलान् समुत्पाट्य विवृद्धकायाः प्रदुद्रुवुः तं प्रति राक्षसेन्द्रं तेषां प्रहारान् सचकार मोगान् रक्षोधिपः बाणशतैः शिताग्रैः तान् वानरेन्द्रान् अपि बाणजालैः बिभेद जाम्बूनदचित्रपुङ्कैः ते वानरेन्द्राः 13 अरिबाणैः भिन्नाः निपेतुः भुवि भीमकायाः ततस्तु तद्वानरसैन्यमुग्रं प्रच्छादयामास सबाणजालैः ते वध्यमानाः पतिताश्च वीराः नानद्यमानाः
भयशल्यविद्धाः शाकामृगाः रावणसायक आर्ताः जग्मुः शरण्यं शरणं स्मरामं ततो महात्मा स धनुर्धनुष्मानाधाय रामः सहसा जगाम तं लक्ष्मणः प्राञ्जलिः अभ्युपेत्य उवाच रामं परमार्थयुक्तं कामम् आर्य सुपर्याप्तः वदाय अस्य दुरात्मनः विदमिष्यामि अहं च एतम् अनुजानीहि मां विभो तम् अब्रवीत् महातेज रामः सत्यपराक्रमः गच्छ यत्नपरश्चापि भव लक्ष्मणसंयुगे रावणो हि महावीर्यः रणे अद्भुतपराक्रमः त्रैलोक्येन अपि संक्रुद्धः दुष्प्रसह्य न संशयः तस्य छिद्राणि मार्गस्व स्वछिद्राणि च लक्षय चक्षुषा धनुषा आत्मानं गोपाय स्वसमाहितः राघवस्य वच श्रुत्वा सम्परिष्वज्य पूज्य च अभिवाद्य च रामाय ययौ सौमित्रिः आहवे स रावणं वारणहस्तबाहुं ददश्च भीम उद्यत दीप्तचापं प्रच्छादयन्तं शरवृष्टिजाले हितान् वानरान् भिन्नविकीर्णदेहान् तमालोक्य महातेज हनुमान् मारुतात्मजः निवार्य शरजालानि विद्युद्रावस रावणं रथं तस्य समासाद्य बाहु उद्यम्य दक्षिणं त्रासयन् रावणं धीमान् हनुमान् वाक्यमब्रवीत् देवदानवगन्धर्वैः यक्षैश्च सहराक्षसैः वध्यत्वं त्वया प्राप्तं वानरेभ्यः तु ते भयं येष मे दक्षिणः बाहुः पञ्चशाखः समुद्यतः विदमिष्यति ते देहे भूतात्मानं चिर उषितं श्रुत्वा हनुमतः वाक्यं रावणः भीमविक्रमः संरक्तनयनः क्रोधात् इदं वचनमब्रवीत् क्षिप्रं प्रहर निःशङ्कं स्थिरां कीर्तिम् अवाप्नुहि ततस्त्वं ज्ञातविक्रान्तं नाशयिष्यामि वानर रावणस्य वच श्रुत्वा वायुसूनुः वचो अब्रवीत् प्रकथं हि मया पूर्वम् अक्षं तव सुतं स्मर एवमुक्तः महातेज रावणः राक्षसेश्वरः आजगान अनिलसुतं तलेन उरसि वीर्यवान् स तल अभिगतः तेन चचाल च मुहुर्मुहुः स्थितः मुहूर्तं तेजस्वी स्थैर्यं कृत्वा महामतिः आजगान च संक्रुद्धः तलेन एव अमरद्विषम् ततः स तेन अभिगतः वानरेण महात्मना दशग्रीवः समाधूतः यथा भूमितले अचलः सङ्ग्रामे तं यथा दृष्ट्वा रावणं तलताडितं ऋषयः वानरा सिद्धाः नेदुः देवाः सह असुरैः अत आश्वस्य महातेज रावणः वाक्यमब्रवीत् साधु वानरवीर्येण श्लाघनीयो असि मे रिपुः रावणेन एव मुक्तस्तु मारुतिः वाक्यमब्रवीत् दिगस्तु मां वीर्यस्य यत्त्वं जीवसि रावण सकृतो प्रहर इदानीं दुर्बुद्धे किं विकतसे ततस्त्वां मामकः मुष्टिः नयिष्यति यमक्षयं ततो मारुतिविक्रवाक्येन कोपः तस्य प्रज्वले संरक्तनयनः यत्नात् मुष्टिम् आवृत्य दक्षिणं पातयामास वेगेन वानर उरसि वीर्यवान् हनुमान् वक्षसि व्यूढे सञ्चचाल पुनः विह्वलं तु तदा दृष्ट्वा हनुमन्तं महाबलं रथेन अतिरथः शीघ्रं नीलं प्रति सम् अभ्यगात् राक्षसानाम् अधिपतिः दशग्रीव प्रतापवान् पन्नगप्रतिमैः भीमैः परस मर्म अभिभेदनैः शरीरे दीपयामास नीलं हरिचमूपतिं स शरओगम् आस्यतः आयस्तः नीलः हरिचमूपतिः करेण एकेन शैलाग्रं रक्षो अधिपतये असृजत् हनुमानपि तेजस्वी सम् आश्वस्तः महामना विप्रेक्षमाणः युद्धयीप्सुः स रोषम् इदमब्रवीत् नीलेन सह संयुक्तं रावणं राक्षसेश्वरम् अन्येन युध्यमानस्य न युक्तम् अभिधावनं रावणो अथ महातेजाः तं शृङ्गं सप्तभिः शरैः आजगान सुतीक्ष्ण अग्रैः तद्विकीर्णं पपातः तद्विकीर्णं गिरेः शृङ्गं दृष्ट्वा हरिचमूपतिः कालाग्निरिव जज्वाल कोपेन परवीरः सो अश्वकर्णद्रुमान् शालां शूतांश्चापि सुपुष्पितान् अन्यांश विविधान् वृक्षान् नीलचिक्षेप संयुगे स तान् वृक्षान् आसाद्य प्रतिचिच्छेद रावणः अभ्यवर्षच्च घोरेण शरवर्षेण पावकिम् अभिवृष्टः शर ओगेन मेघेन इव महाचलः ह्रस्वं कृत्वा ततो रूपं ध्वज अग्रे निपपातः पावकात्मजम् आलोक्य ध्वज अग्रे सम् अवस्थितं जज्वाल रावणः क्रोधात् ततो नीलः ननाद च ध्वज अग्रे धनुषश्च अग्रे किरीट अग्रे च तं हरिं लक्ष्मणो अथ हनुमान् च रामश्चापि सुविस्मिताः रावणो अपि महातेजाः कपिलाघवविस्मितः अस्त्रम् आहारयामास दीप्तम् आग्नेयम् अद्भुतं ततस्ते चुक्रुषुः हृष्टाः लब्धलक्षाः प्लवङ्गमाः नीललाघवसम्भ्रान्तं दृष्ट्वा रावणमाघवे वानराणां च नादेन संरब्धः रावणः तदा संभ्रम आविष्ट हृदयः न किञ्चित् प्रत्यपद्यत
आग्नेयेन अपि संयुक्तं गृहीत्वा रावणशरं ध्वजशीर्षस्थितं नीलम् उद्वैषत निशाचरः ततो अब्रवीत् महातेजा रावणः राक्षसेश्वरः कपे लाघवयुक्तो असि मायया परया सह जीवितं खलु रक्षस्व यदि शक्तो असि वानर तानि तानि आत्मरूपाणि सृजसि त्वम् अनेकशः तथापि त्वां मया युक्तः सायकः अस्त्रप्रयोजितः जीवितं परिरक्षन्तुं जीवितात् भ्रंश इष्यति एवमुक्त्वा महाबाहो रावणः राक्षसेश्वरः सन्धाय बाणम् अस्त्रेण चमूपतिम् अताडयत् सो अस्त्रमुक्तेन बाणेन नीलः वक्षसि ताडितः निर्दह्यमानः सहसा स पपात महीतले पितृबाहात्य संयोगात् आत्मनश्चापि तेजसा जानुभ्यामपतद्भूमौ न तु प्राणैः वियुज्यत विसज्ञं वानरं दृष्ट्वा दशग्रीवः रणोत्सुकः रथेन अम्बुदनादेन सौमित्रम् अभिदुद्रुवे आसाद्य रणमध्ये तं वारयित्वा स्थितो ज्वलन् धनुर्विस्वारयामास राक्षसेन्द्रः प्रतापवान् तम् आह सौमित्रिः अधीनसत्त्वः अधीनसत्त्वः विस्वारयन्तं धनुरप्रमेयम् अवेहि मामद्य निशाचरेन्द्र न वानरांस्त्वं प्रतियोद्धुम् अर्हसि स तस्य वाक्यं प्रतिपूर्णघोषं जाशब्दमुग्रं च निशम्य राजा आसाद्य सौमित्रिमुपस्थितं तं रोषान्वितं वाच उवाच रक्षः दिष्ट्यासि मे राघव दृष्टिमार्गं प्राप्तो अन्तगामि विपरीतबुद्धिः अस्मिन् क्षणे यास्यसि मृत्युलोकं संसाद्यमानः मम बाणजालैः तमाह सौमित्रिः अविस्मयानः गर्जन्तम् उद्वृत्तशिताग्रदंष्ट्रं राजन्न गर्जन्ति महाप्रभावाः विकत्तसे पापकृतां वरिष्ठ जानामि वीर्यं तव राक्षसेन्द्र बलं प्रतापं च पराक्रमं च अवस्थितोऽहं शरश्चापपाणिः आगच्छ किं मोघविकत्तनेन स एव मुक्तः कुपितः ससर्ज रक्षोधिपः सप्त शरान् सुपुङ्कान् तान् लक्ष्मणः काञ्चन चित्रपुङ्कैः चिच्छेदबाणैः निशित अग्रदारैः तान् प्रेक्षमाणः सहसा निकृत्तभोगानिव पन्नगेन्द्रान् लङ्केश्वरः क्रोधवशं जगाम ससर्ज च अन्यान् निशितान् पृषत्कान् स बाणवर्षं तु ववर्ष तीव्रं रामानुजः कार्मुकसम्प्रयुक्तं चुर अर्धचन्द्र उत्तमकर्णिबल्लैः शरांशचिच्छेदन चुक्षुभे च स बाणजालानि अपि तानि मोघानि पश्यन् त्रिदश अरिराजः विस्मये लक्ष्मणलाघवेन पुनश्च बाणान् निशितान् मुमोच स लक्ष्मणश्चापि शिताग्रान् महेन्द्रतुल्यः अशनिभीमवेगान् सन्धाय चापे ज्वलनप्रकाशान् ससर्ज रक्षोधिपतेवताय सतान् प्रचिच्छेदः राक्षसेन्द्रः शितान् शरान् लक्ष्मणम् आजगान शरेण कालाग्निसमप्रभेण स्वयंभुदत्तेन ललाटदेशे स लक्ष्मणः रावणसायक आर्तः चचालचापं शिथिलं प्रगृह्य पुनश्च संज्ञां प्रतिलभ्य कृत्स्रा चिच्छेदवचापं त्रिदशेन्द्र शत्रोः निकृत्तचापं त्रिभिः आजगान बाणैस्तदा दाशरथिः शिताग्रैः ससायक आर्तः विचचाल राजा कृष्णा च संज्ञा पुनराससाद सकृत्तचापः शरताडितः च मद आर्द्रगात्रः रुधिर अवसिक्तः जग्राहशक्तिं स्वयमुग्रशक्तिः स्वयंभुदत्तां युधिदेव शत्रुः सतां सदोम अनलसन्निकाशां वित्रासनां संयति वानराणां चिक्षेपशक्तिं तरसा ज्वलन्तीं सौमित्रये राक्षसराष्ट्रनाथः तामापतन्ति भरत अनुज अस्त्रैः जगानबाणैश्च हुताग्निकल्पैः तथापि सा तस्य विवेशशक्तिः भुजान्तरं दाशरथेः विशालं स शक्तिमान् शक्तिसमाहतः सन् जज्वालभूमौ सरगुप्रवीरः तं विह्वलन्तं सहसा अभ्युपेत्य जग्राह राजा तरसा भुजाभ्यां हिमवान् मन्दरः मेरुः त्रैलोक्यं वा सह अमरैः शक्यं भुजाभ्याम् उद्धर्तुं न शक्यो भरतानुजः शक्त्या ब्राह्म्या तु सौमित्रिः ताडितः अपि स्तनान्तरे विष्णोः अमीमांस्य भागम् आत्मानं प्रति अनुस्मरत् ततो दानव दर्पघ्नं सौमित्रिं देवकण्टकः
तं पीडयित्वा बाहुभ्यां न प्रभुः लङ्घने अभवत्। ततः क्रुद्धः वायुसुतः रावणं सम् अभिद्रवत्। आजगान उरसि क्रुद्धः वज्रकल्पेन मुष्टिना। तेन मुष्टिप्रहारेण रावणः राक्षसेश्वरः जानुभ्याम् अगमद्भूमौ चचाल च पपात च। आसेश्च नेत्रैः श्रवणैः पपात रुधिरं बहु। विगूर्णमानः निश्चेष्टः रथोपस्थ उपाविशत्। विसज्ञः मूर्छितः च आसीत् न च स्थानं सम् आलभत। विसज्ञं रावणं दृष्ट्वा समरे भीमविक्रमं ऋषयः वानराश्चैव नेदुः देवाश्च स असुराः। हनुमानत तेजस्वी लक्ष्मणं रावणार्दितम् आनयत् राघव अभ्यासं बाहुभ्यां परिगृह्यतं। वायुसूनोः सुहृत्वेन भक्त्या परमया च सः शत्रूणामपि अकम्प्यः अपि लघुत्वम् अगमत्कपेः। तं उत्सृज्य सा शक्तिः सौमित्रिं युधि निर्जितं। रावणस्य रथे तस्मिन् स्थानं पुनरुपागमत्। रावणो अपि महातेजाः प्राप्य संख्यामः आहवे। आददे निशितान् बाणान् जग्राह च महद्धनुः। आश्वस्तश्च विशल्यश्च लक्ष्मणः शत्रुसूदनः। विष्णोः भागम् अमीमांस्यम् आत्मानं प्रति अनुस्मरन् निपातितं महावीरं। वानराणां महाचमूं राघवस्तु रणे दृष्ट्वा रावणं सम् अभिद्रवत्। अथ एनम् अनुसङ्क्रम्य हनुमान् वाक्यमब्रवीत् मम पृष्ठं समारुह्य राक्षसं शास्तुमर्हसि। विष्णुः यथा गरुत्मान् आरुह्य अमरवैरिणं। तच्छ्रुत्वा राघवो वाक्यं वायुपुत्रेण भाषितम्। अथ आरुरोह सहसा हनुमन्तं महाकविं। रथस्थं रावणं सङ्ख्ये ददर्श मनुजाधिपः। तम् आलोक्य महातेजाः प्रदुद्राव स रावणं। वैरोचनम् इव क्रुद्धः विष्णुः अभ्युद्यत आयुधः। ज्या शब्दम् अकरोत् तीव्रं वज्रनिष्पेष निष्ठुरं। गिरा गम्भीरया रामः राक्षसेन्द्रम् उवाच तिष्ठ तिष्ठ मम त्वं हि कृत्वा विप्रियम् ईदृशं। क्व नु राक्षसशार्दूल गत्वा मोक्षम् अवाप्स्यसि। यदीन्द्रवैवस्वतभास्करान् वा स्वयम्भुवैश्वानरशङ्करान् वा गमिष्यसि त्वं दशदादिशो वा। तथापि मे न अद्य गतो विमोक्ष्यसे। यश्चैष शक्त्या निगतः त्वया अद्य गच्छन् विषादं सहसा अभ्युपेत्य। स एष रक्षोगणराजः मृत्युः। स पुत्रपौत्रस्य तव अद्य युद्धे। एतेन च अति अद्भुतदर्शनानि शरैः जनस्थानकृत आलयानि। चतुर्दशानि वरायुधानि रक्षसहस्राणि निषूदितानि। राघवस्य वचः श्रुत्वा राक्षसेन्द्रः महाबलः वायुपुत्र महावेगं महन्तं राघवं रणे रोषेण महता आविष्टः पूर्ववैरम् अनुस्मरन्। आजगान शरैः दीप्तैः काल अनलशिखोपमैः। राक्षसेन आहवे तस्य ताडितस्यापि सायकैः। स्वभावतेजोयुक्तस्य भूयः तेजो अभ्यवर्धत। ततो रामः महातेज रावणेन कृतव्रणं दृष्ट्वा प्लवकशार्दूलं क्रोधस्य वशं एवान्। तस्य अभिसङ्क्रम्य रथं सुचक्रं स अश्वध्वजछत्र महापताकम्। ससारथिं स अशनिशूलः खड्गं रामः प्रचिच्छेद शितैः शराग्रैः। अत इन्द्रशत्रुं तरसा जगान बाणेन वज्र अशनि संनिभेन। भुजान्तरे व्यूढसुजातरूपे वज्रेण मेरुं भगवानिव इन्द्रः। यः वज्रपात अशनि सन्निपातात् न चुक्षुभे नापि चचाल राजा। सः रामबाण अभिहतः वृषार्तः चचाल चापं च मुमोच वीरः। तं विह्वलन्तं प्रसमीक्ष्य रामः समाददे दीप्तमथ अर्धचन्द्रं। तेन अर्कवर्णं सहसा किरीटं चिच्छेदरक्षोधिपतेः महात्मा। तं निर्विश आशीविषं सन्निकाशं शान्त अर्चिषं सूर्यमिव अप्रकाशं। गतश्रियं कृत्तकिरीटकूटम् उवाच रामः युधिराक्षसेन्द्रं। कृतं त्वया कर्म महत्स भीमं हतप्रवीरश्च कृतः
त्वया अहं तस्मात् परिश्रान्त इति व्यवस्य न त्वां शरैः मृत्युवशं नयामि प्रयाहि जानामि रणार्दितः त्वं प्रविश्य रात्रिं शरराज लङ्काम् आश्वास्य निर्याहिरति च धन्वी तदा बलं प्रेक्ष्यसि मे रतस्तः तं संयेव मुक्तः हतदर्पहर्षः निकृत्तचापः स हुत अश्वसूतः शरार्दितः भग्नमहाकिरीटः विवेशलङ्कां सहसा स्म राजा तस्मिन् प्रविष्टे रजनीचरेन्द्रे प्रकाशबलेवान् देवदानवरात्रौ हरीन् विशल्यान् सह लक्ष्मणेन चकार रामः परम आहव अग्रे तस्मिन् प्रभग्ने त्रिदशेन्द्रशत्रौ सुरासुराः भूतगणादिशश्च ससागराः स ऋषिमहोरगाश्च तथैव भूमि अम्बुचराः प्रहृष्टाः इत्यादि श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 19षष्टितमः सर्गः सीतारामाभ्यां नमः। षष्टितमः सर्गः स प्रविश्य पुरीं लङ्कां रामबाणभयार्दितः भग्नदर्पस्तदा राजा बभूव व्यथित इन्द्रियः मातङ्ग इव सिंहेन गरुडेनैव पन्नगः अभिभूतः अभवद् राजा राघवेण महात्मना ब्रह्मदण्डप्रतीकानां विद्युच्चलितवर्चसां स्मरन् राघवबाणानां विव्यते राक्षसेश्वरः स काञ्चनमयं दिव्यम् आश्रित्य परम आसनं विप्रेक्षमाणः रक्षांसि रावणः वाक्यमब्रवीत् सर्वं तत्खलु मे मोघं यत्तं तप्तं परमं तपः यत्समानः महेन्द्रेण मानुषेण विनिर्जितः इदं तद्ब्राह्मणः घोरं वाक्यं माम् उपस्थितं मानुषेभ्यः विजानीहि भयं त्वमिति तत्तथा देवदानवगन्धर्वैः यक्षराक्षसपन्नगैः अवध्यत्वं मया प्रोक्तं मानुषेभ्यः न याचितं तमिमं मानुषं मन्ये रामं दशरथात्मजम् इक्ष्वाकुकुलजातेन अनरण्येन यत्पुरा उत्पत्स्यति हि मद्वंशपुरुषः राक्षस अधम यः त्वं स पुत्रं स अमात्यं स बलं स अश्वसारथिं निगनिष्यति संग्रामे त्वां कुल अधम दुर्मते शप्तो अहं वेदवत्या च यथा सा दर्शिता पुरा सा इयं सीता महाभागा जाता जनकनन्दिनी उमानन्दीश्वरश्चापि रम्भा वरुणकन्यका यथोक्ताः तत् मया प्राप्तं न मिथ्या ऋषिभाषितम् एतदेव समागम्य यत्नं कर्तुमिह अर्हत राक्षसाश्चापि तिष्ठन्तु चर्या गोपुरमूर्धसु स च अप्रतिम गाम्भीर्यः देवदानवदर्पः ब्रह्मशाप अभिभूतस्तु कुम्भकर्णः विबोध्यतां समरे जितम् आत्मानं प्रहस्तं च निषूदितं ज्ञात्वा रक्षो बलं भीमम् आदिदेशमहाबलः द्वारेषु यत्नः क्रियतां प्राकारश्च अधिरुह्यतां निद्रावशसमाविष्टः कुम्भकर्णः विबोध्यतां सुखं स्वपिति निश्चिन्तः काम उपगतचेतनः 9, 7, 10, 8 च मासान् स्वपिति राक्षसः मन्त्रं कृत्वा प्रसुप्तो अयम् इतस्तु नवमे अहनि तं तु बोधयत क्षिप्रं कुम्भकर्णं महाबलं स हि संख्ये महाबाहुः ककुदं सर्वराक्षसां वानरान् राजपुत्रौ च क्षिप्रमेव हनिष्यति येष केतुः परं संख्ये मुख्यः वै सर्वरक्षसां कुम्भकर्णः सदा शेते मूढः ग्राम्यसुखे रतः रामेण अभिनिरतस्य संग्रामे अस्मिन् सुदारुणे भविष्यति न मे शोकः कुम्भकर्णे विबोधिते किं करिष्यामि अहं तेन शक्रतुल्यबलेन हि ईदृशे व्यसनं घोरे यो न साह्याय कल्पते ते तु तद्वचनं श्रुत्वा राक्षसेन्द्रस्य राक्षसाः जग्मुः परमसम्भ्रान्ताः कुम्भकर्णनिवेशनं ते रावणसमादिष्टाः मांसशोणितभोजनाः गन्धं माल्यं महद्भक्ष्यम् आदाय सहसायैः तां प्रविश्य महाद्वारं सर्वतो योजन आयताम् कुम्भकर्णगृहं रम्यां पुष्पगन्धप्रवाहिनीं कुम्भकर्णस्य निःश्वासात् अवधूताः महाबलाः प्रतिष्ठमानाः कृष्णेन यत्नात् प्रविविशुः गुहां तां प्रविश्य गुहां रम्यां रत्नकाञ्चनकुट्टिमां ददृशुः नैऋतव्याघ्राः
शयानं भीमविक्रमं ते तु तं विकृतं सुप्तं विकीर्णम् इव पर्वतं कुम्भकर्णं महानिद्रं समेताः प्रत्यबोधयन् ऊर्ध्वरोम अञ्चिततनुं श्वसन्तम् इव पन्नगं भ्रामयन्तं विनिश्वासैः शयानं भीमविक्रमं भीमनासापुटं तं तु पाताल विपुल आननं शयने न्यस्तसर्वाङ्गं मेदोरुधिरगन्धिनं काञ्चन अङ्गद नद्द अङ्गं किरीटेन अर्कवर्चसं ददृशुः नैऋतव्याघ्रं कुम्भकर्णम् अरिन्दमं ततश्चक्रुः महात्मानः कुम्भकर्णस्य च अग्रतः मृगाणां महिषाणां च वराहाणां च सञ्चयान् चक्रुः नैऋतशार्दूलाः राशिम् अन्नस्य च अद्भुतं ततः शोणितकुम्भांश्च मांसानि विविधानि च पुरस्तात् कुम्भकर्णस्य चक्रुः 13 शत्रवः लिलिपुश्च परार्घ्येन चन्दनेन परन्तपं दिव्यैर् आश्वासयामासुः माल्यैः गन्धैश्च गन्धिभिः धूपगन्धांश्च ससृजुः तुष्टुश्च परन्तपं जलदा इव च आनेदुः यातु दानाः ततस्ततः शङ्कांश्च पूरयामासुः शशाङ्कसदृशप्रभान् तुमुलं युगपच्चापि विनेदुः चापि अमर्षिताः नेदुः आस्फोटयामासुः चिच्चिपुस्ते निशाचराः कुम्भकर्णविबोधार्थं चक्रुः ते विपुलं स्वरं स शङ्खभेरीपणवप्रणादं स आस्फोटितज्ज्वेलितसिंहनादं दिशो द्रवन्तवन्तः त्रिदिवं किरन्तः श्रुत्वा विहङ्गाः सहसा निपेतुः यदा भृशं तैः निनदैः महात्मानः कुम्भकर्णः बुबुधे प्रसुप्तः ततो भुशुण्डीः मुसलानि सर्वे रक्षोगणाः ते जगृः गदाश्च तं शैलशृङ्गैः मुसलैर्गदाभिः वक्षस्थले मुद्गरमुष्टिभिश्च सुखप्रसुप्तं भुवि कुम्भकर्णं रक्षांसि उदग्राणि तदा निजग्नुः तस्य निश्वासवातेन कुम्भकर्णस्य राक्षसाः कुम्भकर्णस्य स्थातुं शेकुः न च अग्रतः ततः परिहिता गाढं राक्षसा भीमविक्रमाः मृदङ्गपणवान् भेरीः शङ्खकुम्भगणांस्तथा 10 राक्षससाहस्रं युगपत् पर्यवारयत् नीलाञ्जनचयाकारं ते तु तं प्रत्यबोधयन् अभिघ्नन्तः न दन्तश्च न च सम्बुबुधे तदा यदा च एनं न शेकुः ते प्रतिबोधयितुं तदा ततो गुरुतरं यत्नं दारुणं सम् उपाक्रमन् अश्वान् उष्ट्रान् खरान् नागान् जग्नुः दण्डकषा अङ्कुशैः भेरीशङ्ख मृदङ्गाश्च सर्वप्राणैः अवादयन् निजगृः च अस्य गात्राणि महाकाष्ठकटङ्करैः मुद्गरैः मुसलैश्चापि सर्वप्राणसमुद्यतैः तेन नादेन मगता लङ्का सर्वा प्रपूरिता स पर्वतवना सर्वाः सोऽपि नैव प्रबुध्यते ततो भेरीसहस्रं तु युगपत् सम् अहन्यत मुष्टकाञ्चन कोणानाम् असक्तानां समन्ततः एवमपि अतिनिद्रस्तु यदा नैव प्रबुध्यते शापस्य वशमापन्नः ततः क्रुद्धा निशाचराः ततः कोपसमाविष्टाः सर्वभीमपराक्रमाः तद्बलं रक्षः बोधयिष्यन्तः चक्रुः अन्ये पराक्रमम् अन्ये भेरीः समाजग्नुः अन्ये चक्रुः महास्वनं केशान् अन्ये लेलुपुः कर्णान् अन्ये दशन्ति च उदकुम्भशतानि अन्ये सम् असिञ्चन्त कर्णयोः न कुम्भकर्णः
प्रस्पन्दे महानिद्रावशं गतः। अन्ये च बलिनः तस्य कूटमुद्गरपाणयः मूर्ध्नि वक्षसि गात्रेषु पातयन् कूटमुद्गरान् रज्जुबन्धनबद्धाभिः शतग्निभिश्च सर्वतः वध्यमानः महाकायः न प्राबुध्यत राक्षसः। वारणानां सहस्रं च शरीरे अस्य प्रधावितं कुम्भकर्णः तदा बुद्ध्या स्पर्शं परम् अबुध्यत। सपाथ्यमानैः गिरिशृङ्गवृक्षैः अचिन्तयन् तान् विपुलान् प्रहारान् निद्राक्षयात् क्षुद्भयपीडितश्च विजृम्भमाणः सहसा उत्पपात। स नागभोग अचलशृङ्गकल्पौ विक्षिप्य बाहु जितवज्रसारौ विवृत्य वक्त्रं वडवामुखाभं निशाचरः असौ विकृतं जजृम्बे। तस्य जाजृम्भमाणस्य वक्त्रं पातालसन्निभं ददृशे मेरुशृङ्गारे दिवाकर इव उदितः। स जृम्भमाणः अतिबलः प्रबुद्धः तु निशाचरः निःश्वासश्च अस्य संज्ञे पर्वताद् इव मारुतः रूपम् उत्तिष्ठतः। तस्य कुम्भकर्णस्य तद्बभौ युगान्ते सर्वभूतानि कालस्य इव दिदक्षतः। तस्य दीप्त अग्निसदृशे विद्युत्सदृश वर्चसि ददृशाते महानेत्रे दीप्तौ इव महाग्रहौ। ततस्तु अदर्शयन् सर्वान् भक्ष्यांश्च विविधान् बहून् वराहान् महिषांश्चैव बभक्ष स महाबलः आदद् भूभुक्षितः मांसं शोणितं त्रिषितः अपिबत मेदकुम्भांश मद्यांश्च पपौष शक्ररिपुः तदा तेन तृप्तः इति ज्ञात्वा समुत्पेतुः निशाचराः शिरोभिश्च प्रणम्येन सर्वतः पर्यवारयन् निद्रा विशद नेत्रस्तु कलशीकृतलोचनः चारयन् सर्वतो दृष्टिं तान् ददर्श निशाचरान् स सर्वान् सान्त्वयामास। नैऋत ऋषभः बोधनात् विस्मितश्चापि राक्षसान् इदमब्रवीत् किमर्थम् अहम् आदृत्य भवद्भिः प्रतिबोधितः कञ्चित् सुकुशलं राज्ञः भयं वा न इह किञ्चन अथवा ध्रुवम् अन्येभ्यः भयं परम् उपस्थितं यदर्थमेव त्वरितैः भवद्भिः प्रतिबोधितः। अद्य राक्षसराजस्य भयम् उत्पाटयामि अहं धारयिष्ये महेन्द्रं वा शीतयिष्ये तथा अनलं न हि अल्पकारणे सुप्तं बोधयिष्यति मादृशं तद् आख्यार्थतत्त्वेन मत्प्रबोधनकारणम्। एवं ब्रुवाणं सुसंरब्धं कुम्भकर्णमरिन्दमं युपाचः सचिवः राज्ञः कृताञ्जलिः अभाषत। नः देवकृतं किञ्चित् भयमस्ति कदाचन मानुषात्मः भयं राजन् तुमुलं सम्प्रबादते न दैत्यदानवेभ्यः वा भयम् अस्ति नः क्वचित् यादृशं मानुषं राजन् भयम् अस्मान् उपस्थितं वानरैः पर्वताकारैः लङ्का इयं परिवारिता तप्तात् रामात् नः तुमुलं भयं एकेन वारणेन इयं पूर्वं दग्धा महापुरी कुमारः निहतश्च अक्षः स अनुयात्रः स कुञ्जरः स्वयं रक्षोदीपः च अपि पौलस्त्यः देवकण्टकः व्रज इति संयुगे मुक्तः रामेण आदित्यवर्चसा यन्नः देवः कृतः राजा नापि दैत्यदर्शनं न दानवैः कृतः स इह रामेण निर्मुक्तः प्राणसंशयात्। स यूपाच वचः श्रुत्वा भ्रातुः युधि पराभवं कुम्भकर्णः विवृत्ताक्षः यूपाचम् इदमब्रवीत् सर्वम् अद्य एव यूपाच हरिसैन्यं स लक्षणं राघवं च रणे जित्वा ततो द्रक्ष्यामि रावणं राक्षसान् तर्पयिष्यामि हरिणा मांसशोणितैः रामलक्ष्मणयोः चापि स्वयं पास्यामि शोणितम्। रावणस्तु अब्रवीत् हृष्टः राक्षसान् तान् उपस्थितान् द्रष्टुम्
इह इच्छामि यथा न्यायं च पूज्यतां तथा इति उक्त्वा तु ते सर्वे पुनरागम्य राक्षसाः कुम्भकर्णम् इदं वाक्यम् ऊचुः रावणचोदिताः द्रष्टुं त्वां काङ्क्षते राजा सर्वराक्षसपुङ्गवः गमने क्रियतां बुद्धिः भ्रातरं सम्प्रहर्षय कुम्भकर्णः तु दुर्दर्शः भ्रातुराज्ञाय शासनं तथा इति उक्त्वा महावीर्यः शयनात् उत्पपातः प्रक्षाल्यवदनं हृष्टः स्नातः परमहर्षितः पिपासुः त्वरयामास पानं बलसमीरिणं ततस्ते त्वरिताः तत्र राक्षसा रावण आज्ञया मद्यं भक्ष्यांश विविधान् क्षिप्रमेव उपहारयन् पीत्वा घटसाहस्रे द्वे गमनाय उपचक्रमे ईश उत्कटः मत्तः तेजो बलसमन्वितः कुम्भकर्णः बभौरुष्टः कालान्तकपयो यमोपमः भ्रातुः स भवनं गच्छन् रक्षो बलसमन्वितः कुम्भकर्णः पदन्यासैः अकम्पयत मेदिनी स राजमार्गं वपुषा प्रकाशयन् सहस्ररश्मिः धरणीमिव अंशुभिः जगाम तत्राञ्जलिमालयावृतः शतक्रतुग्रहमिव स्वयंभुवः तं राजमार्गस्थम् अमित्रगातिनं वनौकसः ते सहसा बहिस्थिताः दृष्ट्वा अप्रमेयं गिरिशृङ्गकल्पं वितत्रसुः ते सह यूतपालैः केचित् शरण्यं स्मरामं व्रजन्ति केचित् व्यथिताः पतन्ति केचित् दशश्च व्यथिताः पतन्ति केचित् भयार्ताः भुवि शेरते स्म तम् अदृशृङ्गप्रतिमं किरीटिनं स्पृशन्तम् आदित्यम् इव आत्मतेजसा वनौकसः प्रेक्ष्य विवृद्धम् अद्भुतं भयार्दिताः दुद्रुविरे यतस्ततः इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 6तमः सर्गः। सीतारामाभ्यां नमः।